हरिः ओं नमः सर्वेभ्यः। अद्य 20-द्विसहस्रतमवर्षस्य मे मासस्य 16 दिनाङ्के गीताप्रवेशस्य प्रथमभागस्य 24तमकक्षार्थं सर्वेभ्यः स्वागतम्। गतकक्ष्यायाः पुनस्मरणं कृत्वा एकवारम् अग्रे सरामः। गतकक्ष्यायां वयं समासप्रकरणं वयं समापितवन्तः। तत्र द्वन्द्व अव्ययभावसमासे विद्यमानाः विशिष्टभेदाः ये सन्ति इति वयं दृष्टवन्तः। पुनः तत्र अव्ययभावसमासः त्रिधः भवति इत्यपि वयं ज्ञातवन्तः। तथा तत्र अव्ययभावसमासेन तत्र सम्पूर्ण समासप्रकरणं तत्र समाप्तं। तथैव गतकक्ष्यायां ज्ञानं विज्ञानसहितम् इत्यस्मिन् पाठे सनन्तप्रकरणस्य अपि परिचयं किञ्चित् प्राप्तवन्तः। पुनः अस्मिन् वर्गे पुनः तद् एकवारं पुनस्मृत्य वयम् अग्रे सरामः। इदानीं नूतनतया अत्र अस्मिन् वर्गे सनन्तप्रकरणम् अत्र आरभते। अत्र आरम्भात् पूर्वम् एकेपि प्रश्नाः सन्ति चेत् प्रष्टुं शक्नुवन्ति। तर्हि अस्यां कक्षायां वयं सनन्तप्रकरणम् एकवारं दृष्ट्वा तत्र पुनः एकवारं परिचयं दृष्ट्वा रूपनिर्माणम् अपि वयं पश्यामः। तदनन्तरं सनन्तधातूनां पुनः वाक्यप्रयोगः कथं भवति इत्यपि वयं जानीमः। अत्र यथापूर्वं सन् इति प्रत्ययः पुनः तत्र प्रत्ययैः अत्र सामान्यतया धातुनिर्माणं वा प्रातिपदिकनिर्माणं वा क्रियापदस्य निर्माणं वा नामपदस्य निर्माणं वा भवितुम् अर्हति। अत्र सर्वे प्रत्ययाः अत्र उल्लिखिताः सन्ति। अत्र तिङ् इति प्रत्ययेन धातुना क्रियापदस्य निर्माणं भवति। पुनः सुप् इति प्रत्ययेन प्रातिपदिकात् नामपदनिर्माणं भवति। तथैव कृत् प्रत्ययेन धातोः पुनः प्रातिपदिकनिर्माणं भवति। पुनः सनादिप्रत्ययैः तत्र पुनः प्रातिपदिकात् धातुनिर्माणं भवति। पुनः तत्र सन् इति सनादि इति कश्चन गणः वर्तते। तस्मिन् गणे विद्यमानाः केचन प्रत्ययाः सन्ति। तेषु केचन प्रत्ययैः तत्र प्रातिपदिकात् धातुनिर्माणं भवति। अन्ये केचन प्रत्ययाः सन्ति तत्र धातोः धातुनिर्माणं तत्र भवति। अतः अत्र सन् इति यः प्रत्ययः अत्र पठ्यमानः वर्तते सः प्रत्ययः तत्र धातोः धातुनिर्माणार्थम् अयं प्रत्ययः भवति इति जानीमः। अस्तु, अग्रे पुनः तद्धितः इति कश्चन अपि प्रत्ययः वर्तते। तेन प्रातिपदिकात् पुनः नूतनप्रातिपदिकनिर्माणं तत्र भवति। अस्तु, अत्र सामान्यतया सनादिप्रत्ययाः ये सन्ति तैः सामान्यतया धातोः एव निर्माणं भवति। परन्तु मूलं तु प्रातिपदिकं भवेत्, नो चेत् धातुः भवेत्। तथा स्मरामः। अत्र यः सन् इति प्रत्ययः अस्माभिः पठ्यमानः वर्तते तेन धातोः धातुनिर्माणं क्रियते इति जानीमः। अत्र सन् इति प्रत्ययः धातुः प्लस् सन् तत्र धातुः नूतनधातुः भवति। तस्य धातोः नाम वर्तते सनन्तः धातुः इति। सनन्तः इत्युक्ते सन् अन्ते वर्तते यस्य सः सनन्तः इति। अतः सनन्तः धातुः तत्र निर्मीयते। अत्र सामान्यतया रूपाणि पश्यामश्चेत् पठ् इति धातुः तस्य सामान्य लट्लकाररूपं पठति। तत्र सन् प्रत्यये कृते तत्र पिपठिष इति धातुः नूतनधातुः भवति। सः धातुः सनन्तः धातुः भवति। तत्र पुनः यदि धातुः भवति पुनः यथा पठ् इति धातोः यथा दशलकाराः पुनः अन्ये कृत् प्रत्ययस्य योजनेन प्रातिपदिकानां निर्माणं पुनः तत्र तिङ् प्रत्ययस्य योजनेन तत्र लकाररूपाणि यथा भवन्ति तथैव अत्र पिपठिष इत्यस्यापि धातु इति संज्ञा वर्तते। अतः तत्र अपि दशलकाररूपाणि भवन्ति। तथैव
तत्रापि धातोः यत् किमपि कार्यं तत्र उच्यते तत् सर्वमपि अत्र पिपठिष इत्यस्मिन् सनन्ते धातौ कर्तुं शक्यते इति स्मरामः। अत्र पिपठिष इत्यत्र पुनः लट्लकाररूपं पिपठिष्यति इति रूपं भवति। तथैव गम् इति धातुः तत्र गच्छति इति असनन्तरूपं सनन्ते कृते सनन्त धातुरूपं जिगमिष्य इति भवति। पुनः जिगमिष्यति इति लट्लकाररूपं। पुनः क्रीडति चिक्रीडिष पुनः चिक्रीडिष्यति इति लट्लकाररूपं। पुनः नयति निनीश इति सनन्तधातुः निनीशति इति लट्लकाररूपं। पुनः करोति चिकीर्ष इति सनन्तधातुः चिकीर्षति इति लट्लकाररूपं। पुनः भवति बुभूष इति सनन्तधातुः बुभूषति इति लट्लकाररूपम्। अस्तु, अत्र यथा पूर्वं अत्र धातुनिर्माणप्रक्रियाम् एकवारं पश्यामः। दृष्ट्वा पुनः तेन अस्माभिः किञ्चित् अत्र कथम् अत्र एतादृशरूपं तत्र कथं सम्भवति इति ज्ञातुं शक्यते। तेन एकवारं पठामः। परन्तु तत्पूर्वम् अत्र सन् धातोः इत्युक्ते सनन्तधातोः अर्थः कः भवति, नो चेत् कस्मिन् अर्थे सन् इति प्रत्ययः भवति इति पृच्छामश्चेत् यत्र इच्छा इति अर्थः भवति तत्र सनन्त धातोः प्रयोगः शक्यते इति जानीमः। तथैव अनेन सन् प्रत्ययेन धातुनिर्माणं क्रियते इत्यपि जानीमः। अस्तु, इदानीम् एकवारं धातुनिर्माणप्रक्रियाम् एकवारं पश्यामः। परन्तु अत्र पूर्वसूचना एका वर्तते। अनया प्रक्रियया सर्वेषां धातूनामपि धातुरूपं धातुनिर्माणं कर्तुं शक्यते वा पृच्छामश्चेत् स्थूलतया शक्यते। परन्तु मध्ये मध्ये विभिन्न नियमाः पुनः तथैव विशिष्ट अपवादाः विशिष्टनियमाः तत्र मध्ये मध्ये यथास्थानं भवन्ति। अतः साक्षात् अत्र या प्रक्रिया प्रदर्श्यते तां साक्षात् तया अस्माभिः निर्मातुं न शक्यते इति स्मरामः। अत्र केवलम् अत्र अस्माकं ज्ञानार्थम् उदाहरणतया अत्र प्रक्रिया दर्शिता वर्तते। अस्तु, इदानीं सूच् इति धातुः अत्र उदाहरणार्थं स्वीक्रियते। सूच् प्लस् सन् इति प्रत्ययः सर्वदा सनन्तप्रक्रियायां प्रथमं वर्तते धातोः द्वित्वम् इति। इत्युक्ते सूच् इति धातोः द्वित्वं सर्वदा भवति। अतः सूच् प्लस् सूच् प्लस् सन् इत्यत्र अनुबन्धलोपे कृते तत्र सकारः एव तत्र अवशिष्यते, नकारस्य लोपः भवति। अतः सूच् प्लस् स इत्येवम् अवशिष्यते। अतः प्रथमं सोपानं वर्तते द्वित्वम् इति। पुनः तत्र अत्र द्वित्वे कृते प्रथमं यदङ्गं वर्तते तस्य नाम वर्तते अभ्यासः इति। पुनः सम्पूर्ण मिलित्वा द्वयोः अपि नाम वर्तते अभ्यस्तम् इति। सो प्रथम अङ्गस्य नाम अभ्यासः, द्वयोः मिलित्वा द्वयोः नाम वर्तते अभ्यस्तम् इति। अस्तु, अत्र यदि तत्र द्वित्वं भवति अत्र अभ्यासः इत्युक्ते भागस्य प्रथम अङ्गस्य अभ्यासस्य किञ्चन कार्यं तत्र सूच्यते। अतः अत्र सूच् इति अभ्यासः वर्तते। तत्र द्वितीयं सोपानं किं वर्तते, प्रथम हल् एव तत्र अवशिष्यते। अत्र सूच् इत्यत्र सकारः इति एकः हल्, पुनः चकारः अपि हल् वर्तते। तत्र प्रथमसकारस्य तथा तदुत्तर स्वरस्य एव तत्र अवशेषणं भवति। अन्येषां तत्र निष्कासनं तत्र भवति। अतः सु प्लस् सूच्, अतः प्रथम हल् एव शिष्यते इति स्मरामः।
तृतीयं सोपानं वर्तते अभ्यासस्य ह्रस्वः नो चेत् ह्रस्वत्वं तत्र भवति। अत्र सु इति ओकारः दीर्घः ओकारः वर्तते, तस्य ह्रस्वत्वं भवति सु उकारः ह्रस्व उकारः। अतः सु प्लस् सूच् प्लस् स एवं तत्र भवति एतावत्पर्यन्तं। तथैव अग्रे एतावत्पर्यन्तम् अत्र अभ्यासकार्याणि तत्र कृतानि। अभ्यासस्य कार्याणि यथा द्वित्वात् अनन्तरं प्रथमहलः शेषणं, तथैव तत्र पुनः ह्रस्वत्वम् एवं वयं कृतवन्तः। इदानीम् अत्र यदि धातुः सेट् धातुः वा वेट् धातुः वा भवति चेत् तत्र इडागमः भवति इति स्मरामः। अत्र इकारः मध्ये भवति। पुनः अत्र धातुः त्रिधः भवति अस्मिन् प्रकरणे। कथम् इत्युक्ते सेट् इति धातुः, तथैव सेट् वेट् अणिट् एवं त्रिधः भवति धातुः। सेट् इत्युक्ते इकारः इडागमसहितः धातुः सेट्। इडागम रहितः धातुः अणिट्। तथैव इडागमः विकल्पेन भवति इति वेट्। एवं सेट् वेट् अणिट् इत्येवं त्रिधः भवति धातुः। यत्र इडागमः अत्र सेट् धातोः इडागमः नित्यं भवति, तथैव वेट् धातोः इडागमः विकल्पेन भवति, तथैव अणिट् धातोः इडागमः न भवति। अतः यत्र इडागमः इष्यते तत्र अस्यां प्रक्रियायाम् अत्र इडागमः अत्र प्रत्ययात् पूर्वम् अस्माभिः योजनीयः। अतः सु प्लस् सूच् प्लस् इ प्लस् स। अतः अत्र इडागम इट् इति आगमः, तत्र टकारः तस्य लोपः भवति, केवलम् इकारः एव तत्र अवशिष्यते। अस्तु, तर्हि पुनः अत्र एकं वक्तुम् इच्छामि। इडागमः इत्युक्ते कः इत्युक्ते कदाचित् अस्माभिः वयं प्रायशः दृष्टवन्तः स्युः, यथा यदि लृट् लकारं लकाररूपाणि स्मरामः, तत्र कदाचित् इकारः अस्माभिः श्रूयते, यथा लेखिष्यते। अत्र इस्य इत्येव तत्र प्रत्ययः, परन्तु लिख् तत्र ककारपर्यन्तं धातुः, परन्तु तत्र इकारः एकः वर्तते खलु, सः इकारः इडागमात् प्राप्तः इकारः सः। अतः लेखिष्यति तत्र लेखि तत्र इकारः यः अस्ति सः एव तत्र इडागमेन तत्र भवति। तथैव केषुचित् रूपेषु यथा लभ धातोः भविष्यत्कालरूपं लप्स्यति इति भवति, लप्स्यते इति भवति, तत्र इडागमः न भवति। पुनः पा इति धातुः पास्यति इति रूपं, तत्रापि इडागमः न भवति, तत्र इकारः एव न श्रूयते। सो तादृशधातवः अणिटः भवेयुः, नो चेत् वेटः भवेयुः, परन्तु सेटः न भवन्ति। सो तद् वयं स्मरामः। अतः कथं जानीमः इडागमः भवति वा इति वा न वा इति? लृट् लकाररूपे यदि इकारः भवति चेत् तत्र इडागमः भवति इति स्मरामः। परन्तु तत्रापि केचन अपवादाः सन्ति, यथा कृ इति धातुः वर्तते, तस्य लृट् लकाररूपं करिष्यति इति भवति, तत्र करि तत्र इकारः वर्तते, अतः सः धातुः सेट् इति वक्तुं न शक्नुमः। सः धातुः वस्तुतः अणिट् धातुः, तत्र इडागमः एव न भवति, परन्तु तत्र ऋकारान्त धातुः इति कारणेन तत्र इडागमः तत्र भवति। अस्तु, तथा अपवादाः अपि तत्र भवन्ति। अतः अस्मिन् स्तरे किं स्वीकुर्मः? केवलं लृट् अथवा नो चेत् भविष्यत्कालरूपेषु यत्र इकारः श्रूयते सामान्यतया ते धातवः सेट् धातवः इति स्वीकुर्मः।
अस्तु। सो अतः अत्र सूच् इति धातुः अपि सेट् धातुः भवति, अतः अत्र इकारः युज्यते। अतः पुनः इतः परं सामान्यसन्धिकार्यमेव तत्र प्रवर्तते, अतः सुसूचिष इति अन्तिमं रूपं भवति। सुसूचिष इत्येव तत्र सनन्तधातुरूपं भवति। पुनः एतस्मात् वयं अन्यानि रूपाणि निर्मातुं शक्नुमः, यथा सुसूचिषति, तथा पठति पठतः पठन्ति, तथा एवम् एतस्य धातोः अपि रूपनिर्माणं कर्तुं शक्यते। पुनः मया उच्यते अत्र केवलं एषा प्रक्रिया ज्ञानार्थमेव प्रदर्शिता वर्तते, परन्तु तत्र भिन्नभिन्न अपवादाः मध्ये मध्ये भवन्ति, विशिष्टनियमाः तत्र मध्ये प्रचलन्ति, अतः साक्षात् अनया प्रक्रिया निर्मातुं न शक्यते सामान्यतया। परन्तु यदि केचन धातवः अनया प्रक्रिया ऊहितुं शक्यते, अतः रूपस्मरणार्थं स्मरणं सरलतया भवति इति कारणेन अत्र इमां प्रक्रियाम् अत्र प्रदर्शितवान् अस्मि अत्र। अस्तु, वयम् अग्रे चरामः। अत्र पश्यामश्चेत् पठ् प्लस् सन्, तत्र धातुः भवति पिपठिष इति धातुः भवति। पुनः यदि सनन्तधातुः भवति, पुनः तत्र द्वयोः अन्ययोः प्रत्ययोः अपि योजनं तत्र भवितुम् अर्हति। कौ तौ प्रत्ययौ इति पृच्छामश्चेत् उः इति प्रत्ययः तथा हा इति प्रत्ययः। अत्र आ इति प्रत्ययः नास्ति, टाप् इति प्रत्ययः। तत्र टकारस्य पकारस्य अपि लोपः भवति, तदनन्तरम् आ इत्येव तत्र अवशिष्यते, अतः आ इत्येव तत्र वयं वदामः। अतः उः आ इति अत्र द्वयोः प्रत्ययोः तत्र प्रसक्तिर्भवति। पुनः उः इति प्रत्यये कृते रूपं भवति पिपठिषु इति रूपं भवति। पुनः आ प्रत्यये कृते पिपठिषा इति रूपं भवति। अस्तु, पुनः अत्र पिपठिष इति धातोः अर्थः भवति मूलधातुः यदस्ति तस्याः क्रियायाः करणे इच्छा इत्यस्मिन् अर्थे तत्र पिपठिष नो चेत् सनन्तधातोः अर्थः भवति। अतः पिपठिष इति वदामः चेत् पठितुम् इच्छा, पठितुम् इच्छति इत्यस्मिन् अर्थे पिपठिष इति रूपं भवति। अतः बालकः पिपठिष्यति इति वदामः चेत् बालकः पठितुम् इच्छति इति अर्थः भवति। तथैव पिपठिषु इति उ इति प्रत्यये कृते पिपठिषु इति रूपं, तस्य अर्थः भवति यः पठितुम् इच्छति सः पिपठिषुः इति उच्यते। यः पठितुम् इच्छति सः पिपठिषुः। तथैव आ इति प्रत्यये कृते पिपठिषा इति रूपम्, अस्य अर्थः भवति पठितुम् इच्छा इति अर्थः भवति तत्र। अत्र पिपठिष इति धातुः पिपठिषु इति व्यक्तेः द्योतनाय भवति, पिपठिषा इति केवलं तत्र क्रियायाः द्योतने भवति। So that स्मरामः। So pipatisha is just a verb to denote the desire to do something. So pipatisha means a desire to read or wish to read. Pipatishu, one who is wishing or desiring to read. Pipatisha, a desire to read. That's it. So तथा अर्थः भवति। So एकवारम् अग्रे गत्वा वयं पुनः पठामः। So इदानीं रूपत्रयं तत्र वर्तते। पिपठिष इति धातुः, तत्र लकाररूपाणि पुनः कृदन्तरूपाणि अपि तत्र भवन्ति। यथा पिपठिष्यितुं, पिपठिष्यतवान्, तथा कृदन्तरूपाणि भवन्ति। पुनः पिपठिष्यति, पिपठिष्यतः, पिपठिष्यन्ति इत्येवं तत्र लकाररूपाणि अपि तत्र भवन्ति। पुनः तत्र पिपठिषु, तत्र उकारान्त पुंलिङ्गरूपं पिपठिषुः, पिपठिषु, पिपठिषवः इत्येवं रूपाणि तत्र भवन्ति। पुनः पिपठिषा इति आकारान्त स्त्रीलिङ्गरूपं,
पुनः विभक्तिरूपाणि तदनुसारं भवन्ति. अग्रे कानिचन उदाहरणानि वयं पश्यामः. अत्र सरलवाक्यमेकं स्वीकुर्मः. बालकः पाठं पठितुम् इच्छति. So boy wants to read the lesson. So बालकः पाठं पठितुम् इच्छति. अत्र पठितुम् इच्छति इत्यस्मिन् अर्थे सनन्तधातोः प्रयोगं कर्तुं शक्नुमः. अतः पठितुम् इच्छति इत्यस्मिन् स्थाने पिपठिष्यति इति वक्तुं शक्यते. तथैव बालकः पाठं तत् समानं यथास्थानं भवति. So बालकः पाठं पिपठिष्यति. So boy wants to read the lesson. So तथैव अग्रे पिपठिषु इत्यस्य उदाहरणमेकं पश्यामः. बालकः पाठं पिपठिषुः अस्ति. The boy who is desired to read the lesson. So he's here. So that's the meaning. So बालकः पाठं पिपठिषुः अस्ति. So स्मरामः यत्र उ इति प्रत्ययेन निर्मितस्य रूपस्य प्रयोगे पिपठिषु इत्यस्य प्रयोगे सर्वदा कर्मपदस्य द्वितीया विभक्तिः एव भवति, न तु षष्ठी. यथा बालकः पाठस्य पिपठिषुः इति न वदामः, पाठं पिपठिषुः इत्येव तत्र साधुप्रयोगः भवति. तथैव अग्रे पिपठिषा इत्यस्य उदाहरणमेकं पश्यामः. बालकस्य पाठस्य पिपठिषा अस्ति. सो बालकस्य पिपठिषा अस्ति. बालकस्य पिपठिषा कस्य अस्ति? बालकस्य पिपठिषा पाठस्य वर्तते, नो चेत् बालकस्य पिपठिषा पाठस्य अस्ति. सो तथा तत्र पिपठिषा इत्यस्मिन् प्रयोगे एव तत्र षष्ठीप्रयोगः भवति, न तु पिपठिषु प्रयोगे. सो अत्र केऽपि प्रश्नाः सन्ति वा? महोदय, पिपठिषु is like balaka patam pipatishuhu asti. That means pipatishuhu is a noun form and pipatisha is also a noun form. And what is the difference between the two once again, please? तदेव पिपठिषुः इत्युक्ते यः पाठं पठितुम् इच्छति सः. पिपठिषा इत्युक्ते पाठं पठितुम् इच्छा, तावदेव. मम क्लेशः, मम सन्देहः अपि सामान्यम् आसीत्. पिपठिषुः is adjective form. पाठं बालकः पाठं पिपठिषुः अस्ति. That is desirous of learning, or is it a adverb, or is it a adjective or is it a verb form? Because pipatisha is definitely a noun form. Right. It's the desire is becomes the noun. So pipatishu becomes a namapadam only. Right. Yeah. So it's a namapadam, but it's a viseshanam for balaka. Yeah, it's a viseshanam for balaka. Correct. So it's more like an adjective form, adjectival form. Right, but it actually indicates the karta of the action. Remember that. That's very important. Yeah. Pipatisha means it actually points to the karta of the action, but pipatisha just says the action. It doesn't say who is doing it. Yes. Yeah. It is something like saying drinking, reading, desiring, something like that. Yes, that is pipatisha. But pipatisha means one who is actually doing it. Astu Mahadev. Yeah. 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 So pipatisha actually it's more like the actual noun form of the patati form. Like right. Okay. Thank you, Mahadev. Yeah. Like patanam, lekhanam, tatha pipatisha. Yes. Patanam, lekhanam, pipatisha. Yes. Thank you. So if you want to say in a regular comparison, you can say likhati dhatu svikurmaha. Likhati will be equivalent to this form, pipatishati, and pipatishuhu it's something like lekakaha.
So there we actually point to the person who is writing it. Similarly, pipatishu means the person who is actually doing the pipatisha, who is having the pipatisha is called pipatishu. Same way, lekakaha, one who is doing the writing. Similarly, lekhanam is a pure noun form. That's nothing but the pipatisha here. That's equivalent to pipatisha here. So you can actually, the meanings are equivalent to those forms. You can remember that way. So that's all for today. Thanks for watching this video online. If you have any queries or if you want to interact with teachers and course students, please log into forum.sanskrit.today. Subscribe to this channel sanskrit.today to watch more videos like this. Share this video with your friends and interested people or group. And make use of the comment section below the video if you have any feedback or suggestions about this session or the series. And finally, like this video. Thank you. Thanks for watching this video online. Let us meet in the next session. Dhanyavadaha.